लेखनी अस्ति, हस्तः अस्ति, लेखनी हस्ते अस्ति, लेखनी अस्ति, हस्तः अस्ति, लेखनी हस्ततः पतति, लेखनी हस्ततः पतति, चमसः अस्ति, चमसः चषके अस्ति, चमसः चषकतः पतति, जलम् अस्ति, चषकः अस्ति, जलं चषकतः पतति, फलम् अस्ति, वृक्षः अस्ति, फलं वृक्षतः पतति, फलं वृक्षतः पतति, पर्णं वृक्षतः पतति, पुष्पं तः पतति, वानरः अस्ति, वृक्षः अस्ति, वानरः वृक्षतः उत्पतति, वानरः वृक्षतः उत्पतति, फलं वृक्षतः पतति, फलं वृक्षतः पतति, अङ्गनी पतति, अङ्गनी अस्ति, हस्तः, अङ्गनी हस्ततः पतति, हस्तः हस्ततः, वृक्षः वृक्षतः, चषकः चषकतः, चमसः चमसतः, दीपः दीपतः, बालकः बालकतः, जनकः जनकतः, सहोदरः सहोदरतः, विद्यालयः विद्यालयतः, बालकः विद्यालये अस्ति, गृहम् आगच्छति, बालकः विद्यालयतः गृहम् आगच्छति, बालकः विद्यालयतः गृहम् आगच्छति, कार्यालयः अस्ति, जनकः आगच्छति, जनकः कार्यालयतः गृहम् आगच्छति, कार्यालयः कार्यालयतः, कार्यालयतः जनकः गृहम् आगच्छति, आपणः अस्ति, जननी आपणतः मन्दिरं गच्छति, जननी आपणतः मन्दिरं गच्छति, बालकः विद्यालयतः ग्रन्थालयं गच्छति, ग्रन्थालयतः गृहम् आगच्छति, विद्यालयः विद्यालयतः, कार्यालयः कार्यालयतः, आपणः आपणतः, चषकः चषकतः,